वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां निपातार्थप्रकरणे इवार्थविचारे तृतीयम् अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति चन्द्र इव मुखम् इत्यादौ इवादीनां द्योतकत्वमेव इति सिद्धान्तितं। किञ्च उभयत्र साधारणधर्मसम्बन्धे इवादीनां तात्पर्यग्राहकत्वमपि सिद्धान्तितं। द्वितीयः अंशः घन इव श्यामः घननिरूपित सादृश्य एवं रीत्या घननिरूपितं यत् सादृश्यं तत्प्रयोजकम् एवं रीत्या बोधम् उपवर्णयन्ति आलङ्कारिकाः। उपमानश्याम घनाभिन्नः श्यामः देवदत्तः इति बोधः। तृतीयः अंशः अत्र बोधे उपमानानि सामान्यवचनैः इति सूत्रस्थं भाष्यं प्रमाणं। ततः शस्त्री श्यामा वैयधिकरण्या कथं समासः इति आक्षेपः। तस्यामेव उभयं वर्तते इतरधा हि बह्वपेक्ष्यं स्यात् इति भाष्यं तस्य विवरणम्। अनिर्दिश्यमानस्यापि गुणस्य लोके सम्प्रत्ययः भवति इति भाष्यसन्दर्भप्रतिपादनम्। अन्तिमः अंशः साधारणधर्मसम्बन्धः उभयत्र अर्थात् उपमाने उपमेये च शाब्दः इति प्रतिपादनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः इवादीनाम् उपमानता द्योतकत्वम् उभयत्र उपमाने उपमेये च धर्मसम्बन्धे तात्पर्यग्राहकत्वञ्च अयमंशः प्रतिपाद्यते। उपमानश्यामघनाभिन्नः श्यामः देवदत्तः इति एवं रीत्या बोधः अङ्गीकार्यः अयमेव भाष्यसम्मतः इति प्रतिपाद्यते। उपमानानि सामान्यवचनैः शस्त्री श्यामा इत्यादिकम् उदाहरणं। पूर्वोत्तरपदयोः उपमानपरत्वं समासस्य उपमेयपरत्वं यदि तर्हि शस्त्री श्यामा इति तद्रूप असिद्धिः इति विचारः। शस्त्री श्यामः देवदत्तः तादृशस्थले विचारः। अप्राधान्यम् उपसर्जनत्वं गोस्त्रियोरिति सूत्रेण ह्रस्वः भवति। शस्त्री श्यामः संगच्छते किल इत्युक्तौ तित्तिरकल्माषी इत्यादौ अनुपसर्जनलक्षणः ईकारः नाम ङीष् तत्र न प्राप्नोति इति। ततः साधारणधर्मसम्बन्धः उभयत्र शाब्द एव इति प्रतिपाद्यते। तत्र उभयोरपि यदि शस्त्री श्यामा तत्र शस्त्री शब्देन किमुच्यते श्यामा शब्देन किमुच्यते श्यामा शब्देन यदि उपमेयमुच्यते तर्हि उपमानानि सामान्यवचनैः इति समानाधिकरणसमासः कथं प्रवर्तते वैयधिकरण्यात् न प्रवर्तते किल इति आक्षेपस्य समाधानम्। एवं तर्हि तस्यामेव उभयं वर्तते इति भाष्यकृतां समाधानं। शस्त्री शब्दोऽपि उपमेये वर्तते श्यामा शब्दोऽपि उपमेये वर्तते इति समाधानं। ततः एको हि श्यामा शब्दः
उभयत्र शाब्दगुणान्वयः कथम् इति विचारः। उभयत्र साधारणधर्मसम्बन्धे आलङ्कारिकसम्मतिः, इवादिप्रयोगे एवं सदृशादिप्रयोगे बोधे कीदृशं वैलक्षण्यं वर्तते वा न वा, तत्र अर्थभेदः कीदृशः इति एते अंशाः प्रस्तोष्यन्ते। चन्द्र इव मुखं घन इव श्यामः शस्त्री इव श्यामा। एतादृशेषु स्थलेषु इवादयः वर्तन्ते, क्वचित् व इत्यादयः दृश्यन्ते। तत्र इवादीनां स्वसमभिव्याहृते उपमानता द्योतकत्वम् इति पूर्वं सिद्धान्तितं पाठितं पूर्वत्र। किञ्च साधारणधर्मवदुपमेयप्रतीतिं विना उपमानत्वेन प्रतीतिः नैव जायते। अतः चन्द्रः उपमानम् इति चन्द्रस्य उपमानत्वप्रतीतिं प्रति साधारणधर्मवदुपमेयप्रतीतिः हेतुः भवति। अतः उभयत्रापि साधारणधर्मसम्बन्धः अपेक्ष्यते। तत्र इवादीनां तात्पर्यग्राहकत्वं। सादृश्यप्रतीतिः कथम् इति प्रश्नः जायते। सादृश्यप्रतीतिः आर्थी। घन इव श्यामः इत्यादौ इवार्थः सादृश्यं घनश्यामः इत्यत्र पूर्वपदस्य तत्सदृशे लक्षणा इति अन्येषां मतम्, आलङ्कारिकाणां मतम्। घननिरूपितं यत् सादृश्यं तत्प्रयोजकाभिन्नश्यामवदभिन्नः देवदत्तः इति बोधः इति आलङ्कारिकाः अभिप्रयन्ति। परन्तु मञ्जूषाकारः उपमान श्यामघनाभिन्नः श्यामः देवदत्तः इति बोधः अवश्यम् अङ्गीकार्यः, अयमेव भाष्यसम्मतः इति मञ्जूषाकारः अभिप्रैति। अयमेव बोधः भाष्यसम्मतः इति उपमानानि सामान्यवचनैः इति भाष्यपरिशीलनेन ज्ञायते। तत्र भाष्ये किम् उदाहरणं शस्त्री श्यामा इत्युक्तम्। यदि उपमानोपमेययोः भेदः अथवा अभेदो वा तर्हि उपमानोपमेयभावः न सङ्घटते। अतः अस्य सूत्रस्य उदाहरणं किम् इति प्रश्नः कृतः। ततः किमुक्तं? श्यामा शब्दः शस्त्र्याम् उपमाने वर्तते, शस्त्री श्यामा। श्यामा शब्दः शस्त्र्याम् उपमाने वर्तते वा अथवा उपमेये देवदत्तादौ वर्तते वा इति पुनः भाष्ये प्रश्नः कृतः। शस्त्री श्यामा तदुत्तरं किमुक्तं? श्यामा शब्दः शस्त्र्यां वर्तते, समासेन देवदत्तः अभिधीयते। शस्त्री शब्दः शस्त्र्यामेव, श्यामा शब्दोऽपि शस्त्र्यामेव, समासेन देवदत्तः अभिधीयते इति समाधानम् उक्तम्। ततः शङ्का कृता, सत्यं शस्त्री शब्दः एवं श्यामा शब्दः शस्त्र्यामेव उभयं वर्तते, अर्थात् उपमानपरत्वं। तर्हि समासस्य उपमेयवृत्तित्वम् इत्युक्तं भवता। एवं सति शस्त्री श्यामः देवदत्तः इति न सिद्ध्येत्। कुतः इत्युक्तौ शस्त्री शब्दः वर्तते, तस्य श्यामा शब्देन समासः, समासे गुणवचनस्य आश्रयलिङ्गानुविधायित्वम् अयं नियमः। तर्हि शस्त्री श्यामा इति भवेत्। कुतः श्यामा शब्देन शस्त्री उच्यते इत्युक्तं?
శస్త్రీశ్యామः దేవదత్తः శస్త్రీశ్యామः इति रूपं न सिद्ध्येत्। శస్త్రీశ్యామా దేవదత్త అయమేకः ప్రయోగः। శస్త్రీశ్యామः దేవదత్తः ఉభయత్ర తత్ర శస్త్రీవ శ్యామా తత్ర హ్రస్వः కథం ద్వితీయ ప్రయోగే కశ్చన సమాదధాతి అప్రాధాన్యం ఉపసర్జనం గోస్త్రియోరుపసర్జనస్య ఉపసర్జనం నామ అప్రాధాన్యం ఉపసర్జనం యోగో శబ్దः అతః అప్రాధాన్యం దేవదత్తస్య ప్రాధాన్యం శ్యామా శబ్దార్థస్య అప్రాధాన్యం గోస్త్రియోరుపసర్జనస్య హ్రస్వः భవతి కిల ఇత్యుక్తౌ తదనంతరం యది గోస్త్రియోరుపసర్జనస్య इति सूत्रे यदि भवदुक्तरीत्या लौकिकम् अप्राधान्यं यदि स्वीक्रियेत तर्हि आक्षेपः कृतः। कथम् आक्षेपः कृतः? यदि अप्राधान्यं स्वीक्रियेत तर्हि तित्तिरकल्माषी कुम्भकपाललोहिनी कुम्भकपाललोहिनी उभयत्र अनुपसर्जनलक्षणः ईकारः न भवेत्। तित्तिरकल्माष कुम्भकपाललोहित वर्णादनुदात्तात् अथवा तित्तिरकल्माष अन्यतोङीष् स्त्रियां न भवेत्। कुतः? अनुपसर्जनाधिकारे वर्तते। इदानीं भवता किमुक्तम्? उपसर्जनं नाम अप्राधान्यम्। इदानीम् अप्रधानमेव भवति कल्माषशब्दार्थः इति तदेव विप्रियते। तित्तिरकल्माषी तित्तिरशब्दः पुंलिङ्गे वर्तते। तत्समानाधिकरणकल्माषशब्दोऽपि पुंलिङ्गे वर्तते। अतः तित्तिर इव कल्माषः इति समासात् पूर्वं स्त्रियां नास्ति, पुंलिङ्गशब्दः। समासः कृतः तित्तिरकल्माष समस्तस्य स्त्रियां यदि वृत्तिः तदानीं ङीष् प्रत्ययः स्त्रीप्रत्ययविधौ तदन्तविधिना अन्यतो ङीष् प्रत्ययः कार्यः। परन्तु कल्माषस्य उपसर्जनत्वेन अनुपसर्जनाधिकारे वर्तते अन्यतो ङीष् प्रत्ययः कथं प्रवर्तते इति शङ्का जायते। एवं कुम्भकपालशब्दः नपुंसकलिङ्गः तत्समानाधिकरणस्य लोहितशब्दस्यापि नपुंसकलिङ्गत्वं कुम्भकपालमिव लोहितं समासात् पूर्वं वर्णादनुदात्तात् इति ङीष् प्रत्ययस्य प्राप्तिः नास्ति। कुम्भकपाललोहित समासानन्तरं लोहितशब्दस्य उपसर्जनत्वेन लौकिकम् उपसर्जनं समासानन्तरमपि न स्यात् तर्हि कुम्भकपाललोहिनी इति न सिद्ध्येत् इति शङ्का। अतः लौकिकम् उपसर्जनम् अप्राधान्यं स्वीकर्तुं न शक्यते। तर्हि शस्त्रीवश्यामा देवदत्तः शस्त्रीश्यामः इति तत्र ह्रस्वः न सिद्ध्येत् इति शङ्का कृता। पूर्वपदस्य उपमानवृत्तित्वं प्रकारान्तरेण समादधाति। पूर्वपदस्य उपमानवृत्तित्वं श्यामा उत्तरपदस्य उपमेयवृत्तित्वम् आश्रित्य शङ्कां समादधाति। शस्त्रीश्यामः शस्त्र्यां शस्त्रीशब्दः वर्तते। देवदत्ते श्यामा शब्दः वर्तते। शस्त्रीश्यामा इत्यत्र देवदत्तायां श्यामा शब्दः शस्त्रीश्यामः शस्त्रीश्याम स च अन्यः प्रयोगः। विशेष्यं पुंलिसि वर्तते तर्हि अत्रापि ह्रस्वः कर्तव्यः। तित्तिरकल्माषी कल्माषशब्दः उपमेये
स्त्रियां वर्तते ततः स्त्रीप्रत्ययान्तत्वेन कल्माषी शब्देन समासः इति एवं रीत्या समाधानमुक्तम्। तित्तिरकल्माषी कुम्भकपाललोहिनी उभयत्र दोषः नास्ति इति। अर्थात् उत्तरपदं स्त्रियां वर्तते उपमेये इति धिया। शस्त्री श्यामा देवदत्ता तद्वत्। एवमुक्तौ पुनः शङ्का क्रियते, सामान्यगुणवचनः अयं श्यामा शब्दः यदि तस्य उपमेयवृत्तित्वं तर्हि चारितार्थ्यं वर्तते, तर्हि साधारणधर्मवाचकः शब्दः कः? शस्त्रीगतः गुणः नैव निर्दिष्टः, तर्हि साधारणधर्मवदुपमेय इत्यर्थः। उपमानानि सामान्यवचनैः इत्यस्य अर्थः उक्तः। तर्हि सामान्यवचनः शब्दः नास्ति, समासः कथम् इति प्रश्नः। तस्य समाधानमुच्यते, शस्त्र्यां तीक्ष्णादयः बहवः गुणाः। भाष्ये उक्तम्, अनिर्दिश्यमानस्यापि गुणस्य लोके सम्प्रत्ययः। यथा चंद्रमुखी देवदत्ता, चंद्रवृत्ति प्रियदर्शनत्वादि गुणाः अत्र व्यज्यन्ते। एवं शस्त्री श्यामा इत्यत्रापि उपमेये श्रुतः श्यामगुणः उपमानेनापि सम्बध्यते इत्युक्तम्। तर्हि पुनः आक्षेपः क्रियते, उपमानानि सामान्यवचनैः समानाधिकरणाधिकारे तत्सूत्रं वर्तते समानाधिकरणैः सामान्यवचनैः इति। कथं सूत्रार्थः? उपमानत्वेन बोधकानि यानि वर्तन्ते पदानि तानि सामान्यधर्मविशिष्टोपमेयवचनैः समानाधिकरणैः समस्यन्ते इति। तर्हि शस्त्री उपमानं, श्यामा अनेन उपमेयम् उच्यते। समानाधिकरण्यमस्ति वा? नास्ति, वैयधिकरण्यं भिन्नार्थबोधकत्वात्। कथं तत्र समासः इति पुनः आक्षेपः। तस्य समाधानमुच्यते, भाष्येव उक्तं, किं हि वचनान्न भवति इति। उपमानानि सामान्यवचनैः इति वचनबलात् समानाधिकरणाधिकारे इदं सूत्रं यद्यपि वर्तते तथापि व्यधिकरणयोः भवति, अर्थात् वचनसामर्थ्यात्। यदि वचनसामर्थ्यात् व्यधिकरणयोः समासः इति किल भवता उक्तं, तर्हि मया कश्चन दोषः प्रदर्श्यते। मया इत्युक्तौ मञ्जूषायां दोषः प्रदर्शितः। कथं? मृगीव चपला मृगचपला, मृगचपला पुंवद्भावः अपेक्ष्यते। समानाधिकरणलक्षणपुंवद्भावः तत्र अपेक्ष्यते। कुतः? भवदुक्तरीत्या इवार्थः सादृश्यं पूर्वपदार्थस्य निरूपितत्वसम्बन्धेन सादृश्ये। सादृश्य तत्र इवार्थस्य उत्तरपदार्थे अन्वयः। एवं चंद्रनिरूपितं यत् सादृश्यम् इति सादृश्य अनुयोगी एवं रीत्या उत्तरपदार्थे अन्वयः वक्तव्यः। तर्हि चंद्रमुखयोः प्रकृते मृगी चपला अनयोः वैयधिकरण्यात् पुंवत्कर्मधारय जातीय देशीयेषु जातीय देशीययोः अनेन सूत्रेण पुंवद्भावः न प्राप्नोति। तस्य समाधानमुच्यते, एवं तर्हि तस्यामेव उभयं वर्तते इति भाष्ये समाहितम्। श्यामा शब्दः शस्त्र्यां वर्तते, शस्त्री शब्देनापि शस्त्री, समासेन
देवदत्ता अभिधीयते अयमेकः पक्षः। शस्त्र्यां शस्त्री शब्दः देवदत्तायां श्यामा शब्दः अयं द्वितीयः पक्षः। पक्षद्वयेपि दोषः उक्तः। मृगचपल पुंवद्भावादिकं न सिद्ध्येत्, उपमानानि सामान्यवचनैः तत्र समासः न सिद्ध्येत्, एवं रीत्या दोषाः उक्ताः। दोषद्वयम् उक्तम्। शस्त्री सादृश्यात् देवदत्ता शस्त्री शब्देन उच्यते, साधारणनिमित्तात् अभेदोपचारात्। शस्त्री सादृश्यात् देवदत्ता शस्त्री शब्देन उच्यते। तेन शस्त्री शब्देन शस्त्री अपि उच्यते। अयं तृतीयः पक्षः। तस्यामेव उभयं वर्तते इति भाष्यस्य अयम् अभिप्रायः। यतरथा हि बह्वपेक्ष्यं स्यात् इति भाष्यम्। शस्त्री शब्देन उभयं बोध्यते। यतरथा नाम पक्षद्वयं पूर्वम् उपपादितं। प्रथमपक्षे द्वितीयपक्षे च बह्वपेक्ष्यं स्यात्। बह्वपेक्ष्यं तस्य को वा अभिप्रायः? शस्त्रीव श्यामा देवदत्ता इति विग्रहः। तर्हि शस्त्र्यां श्यामा इति एतदपेक्ष्यं स्यात्, अर्थात् श्यामा शब्दः देवदत्तायां वर्तते, शस्त्री शब्दः शस्त्र्यामेव वर्तते। तर्हि शस्त्रीगत श्यामत्वबोधनाय श्यामगुणः पार्थक्येन अपेक्ष्यते। तदेव किमुक्तं भाष्ये? बह्वपेक्ष्यं स्यात् इति। शस्त्री श्यामा तद्वत् इयं देवदत्ता इति विग्रहः। तदा देवदत्तायां श्यामा इति एतदपेक्ष्यं स्यात् इत्युक्तं भाष्ये। तस्य को वार्थः? शस्त्र्यामेव शस्त्री शब्दः, श्यामा शब्दोऽपि शस्त्र्यामेव। तदानीं देवदत्तागतश्यामत्वप्रतिपादनाय श्यामा इत्यपेक्ष्यते, शस्त्रीगतश्यामत्वप्रतिपादनाय आदौ श्यामत्वञ्च सादृश्यनिमित्तम्। एवं स्थिते कश्चन समादधाति श्यामा शब्दस्य आवृत्तिः भवतु, तेन तत्तद्गतत्वेन अर्थात् उपमानगतत्वेन उपमेयगतत्वेन श्यामगुणस्य सम्बन्धः भवति किल इत्युक्तौ तन्नुयुक्तं। कैयटेन किमुक्तं? न च शब्दस्य आवृत्तिरस्ति येन उभयगतं श्यामत्वं प्रतिपादयेत्। अतः शब्दावृत्तिः अत्र स्वीकर्तुं नैव शक्यते। एवञ्च श्यामा शब्दः शस्त्र्यामेव वर्तते इति वा देवदत्तायामेव वर्तते इति वा पक्षद्वयं न युज्यते। सिद्धान्तः कः? तस्यामेव उभयं वर्तते, अन्यथा उभयत्र श्यामत्वप्रकारकबोधः न सिद्ध्येत् इति भाष्यकाराणाम् आशयः। श्यामगुणस्य उभयत्र शाब्दगुणान्वयः, तस्य शाब्द अन्वयं विना साधारणधर्मत्वेन ईषदितरपरिच्छेदकत्वरूप उपमानत्वं शस्त्र्यादीनां न सम्भवति। शस्त्री श्यामा, शस्त्री शब्देन देवदत्ता उपमेयम् उच्यते, शस्त्री अपि श्यामा शब्देनापि देवदत्ता उच्यते। एवञ्च शस्त्री श्यामा शब्दौ उभावपि तस्यामेव उपमेयायामेव भवतः इति उक्तभाष्यस्य आशयः। श्यामा इत्यस्य यदि उपमेयपरत्वं नास्ति तर्हि साधारणधर्मविशिष्ट उपमेयपरत्वरूप सामान्यवचनत्वं नास्ति। उपमानानि सामान्यवचनैः समासः न स्यात्। एवं तर्हि तस्यामेव उभयं वर्तते, समासो न स्यात्
इति भाष्यकाराणाम् आशयः। एवं तर्हि तस्यामेव उभयं वर्तते एतच्चात्र युक्तम् इत्युक्तम्। एतच्च अत्र युक्तम् इति। शस्त्रीशब्दः श्यामाशब्दः उभयमपि देवदत्तायामेव वर्तते इति। उपमेयेन अभेदाध्यवसायप्रयोजक सादृश्यनिर्वाहाय श्यामः इति एकमेव पदं वर्तते। एकस्यापि श्यामत्वस्य तन्त्रेण आवृत्त्या वा उपमानेपि सम्बन्धः वक्तव्यः। शब्दावृत्तिः नास्ति, अर्थावृत्तिर्भवतु, अथवा तन्त्रेण प्रयुक्तः, अतः उभयत्रापि तत्र शब्दः सम्बन्धः। अन्यथा सादृश्यनिर्वाहः न भवति। यदि सादृश्यनिर्वाहः न भवति तर्हि तन्मूलक अभेदाध्यवसायस्य अनुपपत्तौ तस्यामेव उभयं वर्तते इति भाष्यम् असङ्गतं स्यात्। अतः साधारणधर्मस्य उभयत्र अन्वयः इति अनेन भाष्येन लभ्यते। उभयत्र साधारणधर्मसम्बन्धः अयमेव विषयः दृढीक्रियते। अत्र सिद्धान्तः कः? तस्यामेव उभयं वर्तते। अस्मिन् पक्षे काचित् शङ्का कृता। कथं शङ्का कृता? बहवश्च शस्त्र्यां गुणाः तीक्ष्णा सूक्ष्मा पृथिरिति कं गुणमाश्रित्य शस्त्री देवदत्तयोः सादृश्यमूलक अभेदाध्यवसायः। प्रागुक्त शङ्ककस्य अयमभिप्रायः। बहवः गुणाः वर्तन्ते इति पूर्वमुक्तं। कं गुणम् आश्रित्य सादृश्यमूलक अभेदाध्यवसायः इति शङ्ककस्य आशयः कैयटेन स्पष्टीकृतः। ततः भाष्ये शङ्का समाहिता। अनिर्दिश्यमानस्यापि गुणस्य भवति लोके सम्प्रत्ययः। अनिर्दिश्यमानः गुणः तथापि तस्य ज्ञानं लोके जायते। यथा चन्द्रमुखी देवदत्ता। चन्द्रे बहवः गुणाः सन्ति। तात्पर्यवशात् प्रियदर्शनत्वं तत्र गुणः अनिर्दिष्टः। तथापि वृद्धव्यवहारात् सादृश्यनिमित्तत्वेन तत्र स्वीक्रियते। एवमेव तदा उपमेये श्रुतसन्निधानात् कथम् उपमानं न स्पृक्ष्यति? कैयटवचनम् एतत्। तत्र उपमानेन स अन्वयार्थं तत् अनिर्दिष्टोपि कश्चन गुणः स्वीकृतः। तर्हि समीपे उपमेयं वर्तते, तेन कुतः न स्पृक्ष्यति? अर्थात् उपमेयेनापि सम्बध्यते। उभयत्र साधारणधर्मसम्बन्धः इति स्पष्टं लभ्यते। उभयत्र साधारणधर्मसम्बन्धः इत्युक्तं किल? तत्र भाष्यं प्रमाणत्वेन प्रदर्श्यते। अनिर्दिश्यमानस्यापि गुणस्य लोके सम्प्रत्ययो भवति इत्युक्तं पूर्वम् उपपादितं। तदनन्तरं भाष्ये पुनः शङ्का कृता। कथं शङ्का कृता? उपमानसमासे गुणवचनस्य विशेषभाक्तत्वात् सामान्यवचनस्य अप्रसिद्धिः। शस्त्री श्यामा अर्थात् बहूनां यः सामान्यमाह स एव सामान्यवचनः। इदानीं द्वयोः किल शस्त्री तस्य देवदत्ता इत्यस्य श्यामत्वगुणः उपमानोपमेयाभ्यामेव सम्बध्यते। बहूनां सम्बन्धः नास्ति, सामान्यवचनत्वं नास्ति, कथं समासः इति प्रश्नः। तस्य समाधानमुच्यते। बहूनां यः सामान्यमाह स एव सामान्यवचनः इति नियमः नास्ति। द्वयोरपि यः सामान्यमाह सोऽपि सामान्यवचनः।
భాష్యే ఏవ సమాహితం. అనేన ఉభయోః సాధారణధర్మసంబంధः శాబ్దः ద్వయోరపి యః సామాన్యమాహ. అనేన కిం లభ్యతే? శాబ్దः సంబంధः. అత ఏవ ఉపమానాని సామాన్యవచనైః ఇతి సూత్రే కిముక్తం? సామాన్యవచనైః ఇత్యుక్తం నతు సామాన్యైః. వచనగ్రహణం ఉభయాన్వయిత్వేన ఉభయగతధర్మవాచకత్వం బోధయతి. అతః బోధः కథం జాయతే? ఉపమానశ్యామఘనాభిన్నः శ్యామः దేవదత్తः इति बोधः जायते. साधारणधर्मसम्बन्धस्य उभयत्र शाब्दत्वे आलङ्कारिकसम्मतिः अपि वर्तते. काव्यप्रकाशे उपमाप्रकरणे यथा इव वादिशब्दाः यत्पराः तस्यैव उपमानता प्रतीतिः इति यद्यपि उपमानविशेषणान्येते स्पष्टमुक्तं तथापि शब्दशक्तिमहिम्ना श्रुत्यैव षष्ठीवत् सम्बन्धं प्रतिपादयन्ति. तत्सद्भावे श्रौति उपमा तथैव तत्र तस्यैव इत्यनेन इवार्थे विहितस्य वतेरुपादाने. तत्र किमुक्तं? शब्दशक्तिमहिम्ना श्रुत्यैव षष्ठीवत् सम्बन्धं प्रतिपादयन्ति. एवञ्च अनेन काव्यप्रकाशग्रन्थसन्दर्भेण साधारणधर्मसम्बन्धः उभयत्र शाब्दः इति स्पष्टं लभ्यते. राज्ञः पुरुषः राजन् शब्दात् षष्ठी विभक्तिः तस्य विशेषणत्वं बोधयति. बोधयन्त्यपि इयं षष्ठी विभक्तिः प्रधाने पुरुषे कुतः विशेष्यं सम्बन्धम् अवगमयति. अयं दृष्टान्तः प्रदर्शितः. एवञ्च इवादयः तथा तत्र तस्यैवेति वतिः उपमानवाचकात् परत्वेन तस्यैव उपमानता प्रतिपादका अपि उपमेयेपि तत्सम्बन्धं प्रतिपादयन्ति इति तस्य ग्रन्थस्य अभिप्रायः. नेक्स्ट. तुल्यसदृशादिशब्दयोगे तेन तुल्यम् इति तेन तुल्यं क्रिया चेद्वतिः इति वतियोगे साधारणधर्मसम्बन्धः अर्थतः लभ्यते. अतः अर्धि इत्युक्तं. पूर्वत्र इवादियोगे साधारणधर्मसम्बन्धः श्रौति. उक्त काव्यप्रकाशग्रन्थसन्दर्भेण साधारणधर्मसम्बन्धः उभयत्र शाब्दः इति स्पष्टतया उक्तं वर्तते. घन इव श्यामः घनश्यामः उपमानश्यामघनाभिन्नः श्यामः देवदत्तः. एवं रीत्या साधारणधर्मसम्बन्धः उभयत्र सम्बध्यते. साधारणधर्मसम्बन्धः उभयत्र सम्बध्यते इति एवं रीत्या बोधः स्वीकार्यः. प्राचीनोक्तः यः बोधः वर्तते सः सुतरां न युक्तः. इवादीनां द्योतकत्वम् उपमानता द्योतकत्वम् एवं तात्पर्यग्राहकत्वम् इति नागेशस्य सिद्धान्तः.